मे 24 मे 24 44 मे 44 मे 48 मे यज्ञेन कल्पन्तां त्रयोविशमे त्रयोविचमे तृतीयवाचमे द्वितीयोहि च पञ्चाविशमे पञ्चावीचमे त्रिवशमे त्रिवत्साच तुर्यवाचमे तुर्योहि च मे यज्ञेन कल्पन्ताम् अशवाच मे पशोहि च मे उक्षा च मे वसा च मे वृषभश मे वेहस मे नडवांस मे धेनुष मे यज्ञेन कल्पन्ताम् वाजाय स्वाहा, प्रसवाय स्वाहा, बीजाय स्वाहा, क्रतवे स्वाहा, वसवे स्वाहा, हरपतये स्वाहा, नये मुखाय स्वाहा, उदाय वैनगुंसिनाय स्वाहा, वैनगुंसिनाध्यायनाय स्वाहाध्याय भवना स्वाहा, भुवनस्य पते स्वाहाधिपते स्वाहा। प्रजापतये स्वाहा। इयं तेरान्मृत्यासि यन्तासि यम ओजेत्वावस्थें त्वां प्रजानां त्वाधिपत्याय आयुर्यज्ञेन कल्पतां, प्राणो यज्ञेन कल्पतां, चक्षुर्यज्ञेन कल्पतां, श्रोत्रं यज्ञेन कल्पतां, वाग्यज्ञेन कल्पतां, मनो यज्ञेन कल्पतां, यज्ञेन ब्रह्मा यज्ञेन कल्पतां, ज्योति कल्पतां, स्वर्यज्ञेन कल्पतां, पृष्ठं यज्ञेन कल्पतां, यज्ञो यज्ञेन कल्पताम्, अस्तोमश्च दिवश्च दिक् साम च बृहच्च रन्थरं च षड्देवा अगन्मामिता अहों मा प्रजापतेः अहों वेट। क्या करते हो रे? क्या कर रहे? लाइव पर। हरि ओम। प्रपदे मनो यजुः प्रपदे साम प्राणं प्रपदे चक्षुः श्रोत्रं प्रपदे वागोजा सहोजो मयि प्राणापानो यन्मे छिद्रं चक्षुः हृदयस्य मनसो बलि हृदयं प्रहितं तद्धातु सन्नो भवतो भवस्य बृहस्पतिः। ॐ कस्त्वा सत्यो मदानो ममं सिद्धो पदन्दसा ददाचिदारुजे वसो अखीनो सखीनाम।